अस्य श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं। पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम्। अनुग्रहपरामृद्धि मनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम्। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां। नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां। सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं। पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम्। अनुग्रहपरामृद्धि मनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम्। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां। नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां। सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं। पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम्। अनुग्रहपरामृद्धि
मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं
रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजां अनुग्रहपरामृद्धि मनघां हरिवल्लभां आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहं प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजां अनुग्रहपरामृद्धि मनघां हरिवल्लभां आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहं प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं
पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्
आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां
पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां
नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं
भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम्
पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहन्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्तैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपा मुमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा। इति श्री स्कन्दमहापुराणे श्रीहनुमत्कृता जानकी स्तुतिः सम्पूर्णम्।